विषाविधेमा ॐ हिरण्यगर्भ समवर्तदाग्रे भूतस्य जातः पतिरेक आसीत् स दातार पृथिवीं व्यामते मां कस्मै देवाय हविषाविधेमा ॐ आत्मना बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं कस्य मृत्युः तस्मै देवाय हविषा विधेम ॐ येन द्यौरुद्रा पृथिवी च गृहा येन स्वस्तपितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम ॐ यः प्राणतो निमिषतो मैत्रैक इद्राजा जगतोपभूव य ईशे अस्य द्विपदः चतुष्पद कस्मै देवाय हविषा विधेम Now we have last program distributing mementos to everyone. Every mementos are collect చేసుకొని dinner కి వెళ్ళిపోండి.